Arya and welcome to all the Divine Atma Jyotis. Um. Um. नमो भगवते वासुदेवाय नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय गुरुर्ब्रह्मा गुरुर्विष्णो गुरुर्देवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः ॐ श्रीं ह्रीं सरस्वत्यै नमः ॐ श्रीं ह्रीं सरस्वत्यै नमः ॐ श्रीं ह्रीं सरस्वत्यै नमः हरिः ॐ तत्सत् श्रीगुरुभ्यो नमः हरि ओम् एव्रिवन् एण्ड् वेल्कम् टु अनदर् सेशन् आफ् गीतायोग टुडे लेटेस्ट लर्न 2.10, 11 एंड 12. यू विल बी हीरिंग पद्मजीज़ वाइज़ फ़ॉलोड्ड बाय माय वाइज़. आल ऑफ यू प्लीज़ रिपीट इन म्यूट. तम. तम. उवाचा. उवाचा. कृषि के शाह. कृषि के शाह. प्रहसन. प्रहसन इव इव भारत भारत सेनयोहो सेनयोहो उभयोहो उभयोहो, उभयोहो मध्ये मध्ये विशीदन्तं विशीदन्तं इदं इदं वचह वचह तमुवाच ऋषिकेशः तमुवाच ऋषिकेशः प्रहसन्निव भारत प्रहसन्निव भारत सेनयोरुभयोर्मध्ये सेनयोरुभयोर्मध्ये ीदन्तमिदं वचः विषीदन्तमिदं वचः तमुवाच ऋषिकेशः प्रहसन्निव भारत तमुवाच हृषिकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः तमुवाच ऋषिकेशः प्रहसन्निव भारत सेनयोर् उभयोर्मध्येदन्तमिदं वचः तमुवाच हृषिकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः ओ भारत ಇನ್ ದಿಡ್ ಶ್ರೀಕೃಷ್ಣ ಓ ಭಾರತ ನಂತರ ಎರಡೂ ಸೇನೆಗಳ ಮಧ್ಯದಲ್ಲಿ ಹಸನ್ಮುಖಿಯಾದ ಶ್ರೀಕೃಷ್ಣನು ದುಃಖಿತ ಅರ್ಜುನನಿಗೆ ಈ ಕೆಳಗಿನ ಮಾತುಗಳನ್ನು ಹೇಳಿದನು ಇಲ್ಲಿ ಧೃತರಾಷ್ಟ್ರನನ್ನು ಭಾರತ ಎಂದು ಸಂಬೋಧಿಸಲಾಗಿದೆ ಶ್ರೀ ಶ್ರೀ ಭಗವಾನ್ ಭಗವಾನ್ ಅಶೋಚ್ಯಾನ್ अन्वशोच अन्वशोच प्रज्ञा प्रज्ञा वादान, वादान च, च, भाषसे भाषसे, गत, गत गत आसून आसून अगत अगत, अगत असून च न न अनुशोचन्ति अनुशोचन्ति पण्डिताः पण्डिताः श्रीभगवानुवाच श्रीभगवान् उवाच अशोच्यान् अन्वशोचस्त्वम् अशोच्यान् अन्वशोचस्त्वम् प्रज्ञा वादांश्च भाषसे प्रज्ञावादांश्च भाषसे गतासू न गतासूंश्च गतासून गतासूंश्च गता सून गता नानुशोचन्ति पण्डिताः नु पण्डिताः श्रीभगवानुवाच श्रीभगवान् उवाच अशोच्यान् अन्वशोचस्त्वम् प्रज्ञावादांश्च भाषसे अशोच्यान् अन्वशोचस्त्वम् ज्ञावादांश्च भाषसे गतासूतासूंश्च गतासून गतासूंश्च नानुशोचन्ति पण्डिताः गता गता नानुशो श्रीभगवानुवाच अशोच ज्ञान अन्वशोचस्त्वं प्रज्ञावादांश्च भाषसे गता सूना गता सूंच नानुशोचन्ति पंडिताः श्री भगवानुवाच अशोच्यान अन्वशोचस्त्वं प्रज्ञावादांच भाषसे गता सून गता सूंच नानुशोचन्ति पंडिताः द सुप्रीम लॉर्ड सेड व्हाइल यू स्पीक वर्ड्स ऑफ विजडम यू आर मोनिंग फॉर दैट व्हिच इज नॉट वर्थी ऑफ ग्रीफ द वाइज लैमेंट नाइदर फॉर द लिविंग नॉर फॉर द डेड ಶ್ರೀ ಭಗವಾನ್ ಹೇಳಿದರು ನೀನು ಬುದ್ಧಿವಂತಿಕೆಯ ಮಾತುಗಳನ್ನು ಹೇಳುತ್ತಿದ್ದೀಯಾ ಹೌದು ಆದರೆ ದುಃಖಕ್ಕೆ ಯೋಗ್ಯವಲ್ಲದಕ್ಕೆ ದುಃಖಿಸುತ್ತಿದ್ದೀಯಾ ಜ್ಞಾನಿಯು ಬದುಕಿರುವವರಿಗಾಗಿ ಅಥವಾ ಸತ್ತವರಿಗಾಗಿ ಶೋಕಿಸುವುದಿಲ್ಲ न न तु तु एव एव अहम् अहम् जातु जातु न न आसम् आसम् न न त्वम् त्वम् न न इमे इमे जन जन अधिपाह अधिपाह न न च च, च एव एव न न भविष्यमः भविष्यमः सर्वे सर्वे वयम् वयम् अतः अतः परम परम नत्वे वाहं जातु नासं

परम् सर्वे वयमतः परम् न त्वेवाहम्नासं न त्वं नेमे जनाधिपाः नत्वेवाहं जातुनासं न त्वं नेमे जनाधिपाः न चैव न भविष्यामः सर्वे वयमतः परम् न चैव न भविष्यामः सर्वे वयमतः परम् न त्वेवाहं जातुनासं न त्वं नेमे जनाधिपाः न चैव न भविष्यामः सर्वे वयमतः परम् न त्वेवाहं जातुनासं न त्वं नेमे जनाधिपाः न चैव न भविष्यामः सर्वे वयमतः परम् ನೆವರ್ ವಾಸ್ ದೇರ್ ಅ ಟೈಮ್ ವೆನ್ ಐ ಡಿಡ್ ನಾಟ್ ಎಕ್ಸಿಸ್ಟ್ ನಾರ್ ಯು ನಾರ್ ಆಲ್ ದೀಸ್ ಕಿಂಗ್ಸ್ ನಾರ್ ಇನ್ ದ ಫ್ಯೂಚರ್ ಶಾಲ್ ಎನಿ ಆಫರ್ಸ್ ನಾನು ಯಾವ ಕಾಲದಲ್ಲಿಯೂ ಇರಲಿಲ್ಲವೆಂಬುದೇ ಇಲ್ಲ ನೀನು ಮತ್ತು ಈ ರಾಜರೂ ಇರಲಿಲ್ಲವೆಂಬುದೇ ಇಲ್ಲ ಇನ್ನು ಮುಂದೆಯೂ ನಾವೆಲ್ಲರೂ இரவில் இல்லவெம்புதே இல்ல ஊ அசதோம சத்மய தமசோமா ஜோதிர்மய மருத்தோர்மா अमृतं गमय ॐ शान्ति शान्ति शान्तिः मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम् लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु हरिः ओं सर्वं श्रीकृष्णार्पणमस्तु हरि ओम् एव्रिवन् अण्ड् थेङ्क् यु फर् जाय्निङ्ग् टुडे हरि ओं हरि ओम् Thank you, Vijay ji and Padma ji. Thank you. Thank you. Thank you. Thank you.